समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आचमनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्मा तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। श्रीब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। पुष्पाञ्जलिं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। संसारसमुद्रताय नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यपूजनाभ्यां नमो नमः। श्रीगुरुपादुकाभ्यां कवित्ववाराशिसागराभ्यां दौर्भाग्यदावामुदमालिकाभ्यां दूरीकृतानं प्रविपत्ततेभ्यां नमो नमः। श्रीगुरुपादुकाभ्यां
सर्वविघ्नविनाशकाभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टगतिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कृपालिमौली व्रजरत्नकान्ति सरिद्विराज कन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां चार्यादिसंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां एतादेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेभ्या वनस्पति क्षमया दर्धस्योजसा अग्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेभ्या वनस्पति क्षमया दर्धर्स्योजसा यत्ते अग्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेभ्या वनस्पति क्षमया दर्धर्स्योजसा यत्ते अग्रस्य विद्युतो दिवो वर्षन्ति वर्षयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेभ्या वनस्पति क्षमया दर्धर्स्योजसा यत्ते अग्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेभ्या वनस्पति क्षमया दर्धर्स्योजसा यत्ते अग्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः अन्नाद्भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अद्यान्वचारिषं रसेना समगस्महि पयस्वानज्ञादय
भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः आपो अध्यान्मचारिषं रसेना समगस्महि वयस्वानग्नागहि तमांसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः आपो अध्यान्मचारिषं रसेना समगस्महि वयस्वानग्नागहि तमांसा सृजवर्चसा अन्नात् भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः आपो अध्यान्मचारिषं रसेना समगस्महि वयस्वानग्नागहि तमांसा सृजवर्चसा अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीभवीः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीभवीः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निभवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् यथा वायुं समाश्रित्य वर्तन्ते सर्वचण्डवाः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामि ते मघ्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्नियुद्वता यथा वायुं समाश्रित्य वर्तन्ते सर्वचण्डवाः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामि ते मघ्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्नियुद्वता
तमाश्रित्य पतन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य पतन्ते सर्वाश्रमाः वायो शुक्रो अयामिते मध्वो अग्रं देवेष्टिषु आयाहि सोमपीडये स्मार्हो देव्योद्वता हे अमृतं विभृतो ये हविंषि ये श्रुत्या विभृतो ये मनुष्या हे अमृतं विभृतो ये हविंषि ये श्रुत्या विभृतो ये मनुष्या ध्यावत् पृथिवी भवतं ये श्रोणे ध्यावत् पृथिवी भवतं ये श्रोणे तेनो मुञ्चतमां वासाः नमस्तुत्याद्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे नमस्तुत्याद्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे हवींषि सूरीश्वरा हवींषि सूरीश्वरा भूमिमङ्गलं भूमिमङ्गलं उदगमङ्गलं उदगमङ्गलं अग्निमङ्गलं अग्निमङ्गलं वायुमङ्गलं वायुमङ्गलं गगनमङ्गलं गगनमङ्गलं सूर्यमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं चन्द्रमङ्गलं जीवमङ्गलं जीवमङ्गलं जगतमङ्गलं जगतमङ्गलं देहमङ्गलं देहमङ्गलं मनोमङ्गलं मनोमङ्गलं आत्ममङ्गलं आत्ममङ्गलं भूमिमङ्गलं उदगमङ्गलं अग्निमङ्गलं वायुमङ्गलं गगनमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं जीवमङ्गलं जगतमङ्गलं देहमङ्गलं मनोमङ्गलं आत्ममङ्गलं सर्वमङ्गलं भवतु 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 सर्वमङ्गलं भवतु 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 सर्वमङ्गलं भवतु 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 भूमिमङ्गलं भूमिमङ्गलं उदगमङ्गलं उदगमङ्गलं अग्निमङ्गलं अग्निमङ्गलं वायुमङ्गलं वायुमङ्गलं गगनमङ्गलं गगनमङ्गलं सूर्यमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं चन्द्रमङ्गलं जीवमङ्गलं जीवमङ्गलं जगतमङ्गलं जगतमङ्गलं देहमङ्गलं देहमङ्गलं मनोमङ्गलं मनोमङ्गलं आत्ममङ्गलं आत्ममङ्गलं भूमिमङ्गलं उदगमङ्गलं अग्निमङ्गलं वायुमङ्गलं गगनमङ्गलं सूर्यमङ्गलं चन्द्रमङ्गलं
बुद्ध्यहङ्कारचित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायुः चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवा